सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिम् विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम्। पुरुष एवेदगुम् सर्वम् यद्भूतम् यच्च भव्यम् उतामृतत्वस्येशानः यदन्नेनातिरोहति। एतावानस्य महिमा अतो ज्यायागिश्च पूरुषः। पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतम् दिवि। त्रिपादोर्ध्व उदैत्पुरुषः पादोऽस्येहा भवात् पुनः।